भगवद्गीते अध्याय हदिनारु दैवासुरसम्पद्विवागयोग वसुदेवसुतन्दंसचाणूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसासत्यमक्रोधस् त्यागश्शान्तिरपैशुनं दयाभूतेष्वलोलुप्पं मार्दवं ह्रीरचापलम् तेजः क्षमादृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानञ्चाभ्यजातस्य पार्थसम्पदमासुरीम् दैवीसम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदं दैवीम् जातोऽसि पाण्डवसर्गो लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थमे शृणु प्रवृत्तिं च निवृत्तिञ्च जनानां विदुरासुराः न शौचन्नापि चाचारो न विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किनन्यत्कामहैतुकम् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतोहिताः काममाश्रित्य दुष्फुरन् दम्भमानमदान्विताः मोहाद्गृहीत्वा सद्ग्राहान् प्रवर्तन्ते चु चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धात् कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्से मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ़्योभिजनवानस्मी कोण्योस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञान विमोहिताः अनेक चित्त विभ्रांत आत्मसंभाविता धनमदाता यजंते नाम यद्नस्ते दंभ्यूवक अहंकार बल दर्प काम क्रोध्रिता प्रदुशनोंभ्यसूयका तान हिशत क्रूरान् संसारेसु नाधमा क्षिम्यजसुभान्सुरीशोनिषु आसुरी योनिमापन्ना मूढ़ा जन्म जन्म्राप्य कौंतेय तथ तो गति त्रिविधन्नकः द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्र यन्त्यजेत् एतैर्विमुक्थकौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति पराङ्गतिम् यश्शास्त्रविधिमुसृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न पराङ्गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु